श्रीकृष्णपरब्रह्मणे नमः। उत्थाय गोप्यो पररात्रभागे स्मृत्वा यशोदासुतबालकेलिं गायन्ति प्रोच्चैर्दधिमन्थयन्त्यो गोविन्द दामोदर माधवेति। जग्दोऽथ दत्तो नवनीतपिण्डो गृहे यशोदा विचिकित्सयन्ती उवाच सत्यं वद हे मुरारे गोविन्द दामोदर माधवेति। अव्यक्तगेहं युवतिः प्रवृद्धा प्रेम प्रवाहादधिनिर्ममन्थः गायन्ति गोप्योऽथ सखी समेता गोविन्द दामोदर माधवेति। क्वचित् प्रभाते दधिपूर्णपात्रे निक्षेप्य मन्दं युवती मुकुन्दम् आलोक्य गानं विविधं करोति गोविन्द दामोदर माधवेति। क्रीडापरं भोजनमज्जनार्दं हितैषिणी स्त्रीतनुजं यशोदा आजूहवत्प्रेम परिप्लुताक्षी गोविन्द दामोदर माधवेति। सुखं शयानं निलये च विष्णुं देवर्षिमुख्या मुनयः प्रपन्नाः तेनाच्युते तन्मयतां व्रजन्ति गोविन्द दामोदर माधवेति। विहाय निद्रामरुणोदये च विधाय कृत्यानि च विप्रमुख्याः वेदावसाने प्रपठन्ति नित्यं गोविन्द दामोदर माधवेति। वृन्दावने गोपगणाश्च गोप्यो विलोक्य गोविन्दवियोगखिन्नां राधां जगुस्साश्रुविलोचनाभ्यां गोविन्द दामोदर माधवेति। प्रभातसञ्चारगतानुगावस्तद्रक्षणार्थं तनयं यशोदा प्राबोधयत्पाणितलेन मन्दं गोविन्द दामोदर माधवेति। प्रवालशोभा इव दीर्घकेशा वाताम्बुपर्णाशनपूतदेहाः मूले तरूणां मुनयः पठन्ति गोविन्द दामोदर माधवेति। एवं ब्रुवाणा विरहातुराभृशं व्रजस्त्रियः कृष्णविषक्तमानसाः विसृज्य लज्जां रुरुदुः स्म सुस्वरं गोविन्द दामोदर माधवेति। गोपी कदाचिन्मणिमञ्जरस्थं सुखं वचो वाचयितुं प्रवृत्ता आनन्दकन्दा व्रजचन्द्रकृष्णा गोविन्द दामोदर माधवेति। गोवत्सबालैः शिशुकाकपक्षं बध्नन्तमम्भोजदलायताक्षं
उवाच माता चुबुकं गृहीत्वा गोविन्द दामोदर माधवेति। प्रभातकाले वरवल्लभौघा गोरक्षणार्थं धृतवेत्रदण्डाः आकारयामासुरनन्तमाज्यं गोविन्द दामोदर माधवेति। जलाशये कालियमर्दनाय यदा कदम्बादपतन्मुरारिः गोपाङ्गनाशुक्रुसुरेच्च गोपा गोविन्द दामोदर माधवेति। कृष्णं वन्दे जगद्गुरुम्।